श्री विष्णु स्तुति तत्र लोके तु विष्णु साक्षात् सनातना चतुर्धा दशधा चैव तथा द्वादशधा पुनः विभिन्नमूर्तिः सततं वर्तते माधवः सदा जाम्बूनदप्रभश्चक्री पूर्वस्यां ऋषिकेशवः पश्चान्नारायणशङ्खी नीलजीमूतसन्निभः इन्दिवरदलश्यामो मधुमान् गोविन्दो दक्षिणे पार्श्वे चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्मकिञ्जल्कसन्निवा अग्नेयामरविन्दाभो मुसलीमधुसूदनः श्रीविक्रमः खड्गपाणि नैरद्य ज्वलनप्रभ वायव्यं वामनो वज्री तरुणादित्यदित्यमां ईशान्यं पुन्दरीका वा श्रीधरपट्टिशायुधा विद्युत्प्रभो यवाच्यं दिशिमुद्गुरी पद्मनाभाष्यार्कपाणि सहस्रार्कसमप्रभः माणिक्यमण्टपस्थानमानुलोम्येन वेष्टते सर्वायुधः सर्वशक्ति सर्वज्ञ सर्वतोमुखः इन्द्रगोपकसङ्काशापाशहस्तोपराजितः दामोदरस्तु सर्वात्मा परमानन्दनिर्भरः